किञ्चन त्रिषु लोकेषु किञ्चन न मे पार्थास्ति कर्तव्यं नानवाप्त नानवाप्त मवाप्तव्यं मवाप्तव्यम् नानवाप्तमवाप्तव्यम्

In this regard, follow my example, Arjuna. In all the three worlds, I have nothing that I have to do, there is nothing that I have gained, and there is nothing for me to gain in the future. Still, టు బీ ఎ రోల్ మోడల్ ఇన్ దిస్ వరల్డ్ ఐ కీప్ పర్ఫార్మింగ్ యాక్షన్స్ ఈ విషయంలో ఉదాహరణగా నన్నే స్వీకరించు పార్థ ఈ మూడు లోకాలలో నాకు ఏ విధమైన కర్తవ్యమూ లేదు నేను పొందినది లేదు పొందవలసినది లేదు అయినా లోకంలో ఒక ఆదర్శాన్ని నిలబెట్టడం కోసం నేను సర్వదా నా కర్మలను ఆచరిస్తున్నాను కదా नमे पार्थास्ति कर्तव्यम् नमे पार्थास्ति कर्तव्यम् नमे पार्थास्ति कर्तव्यम् नमे पार्थास्ति कर्तव्यम् नमे पार्थास्ति कर्तव्यं नमे पार्थास्ति कर्तव्यं नमे पार्थास्ति कर्तव्यं नमे पार्थास्ति कर्तव्यम् न मे पार्थास्ति कर्तव्यम् नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन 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 न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नमे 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 पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं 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 नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि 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 नवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नानवाप्तमवाप्तव्यम् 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 वर्त एव च कर्मणि प्तमवाप्तव्यम् वर्त एव च कर्मणि नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि नमे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि